ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇದು ತುಂಬಾ ವಿಶೇಷ ಮತ್ತು ಶಕ್ತಿಶಾಲಿಯಾದ ದಿನ ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳ್ತಿದ್ದೇನಂದ್ರೆ ಇವತ್ತು ಕೊನೆಯ ಚೈತ್ರ ಶುಕ್ರವಾರ ಮತ್ತು ಇವತ್ತು ಶಿವದೇವರ ವಿಶೇಷ ದಿನವಾದ ಪ್ರದೋಷ ಕೂಡ ಬಂದಿದೆ ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ಒಂದು ತುಂಬಾ ಅಪರೂಪದ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ ಈ ಮಂತ್ರದ ವಿಶೇಷತೆಯಂದ್ರೆ ಈ ಮಂತ್ರದಲ್ಲಿ ಲಕ್ಷ್ಮಿತಾಯಿಯ ಬೀಜ ಮಂತ್ರದ ಜೊತೆ ಸರಸ್ವತಿ ತಾಯಿಯ ಹಾಗೂ ದುರ್ಗಾ ತಾಯಿಯ ಬೀಜ ಮಂತ್ರವೂ ಇದೆ ಜೊತೆಗೆ ಶಿವದೇವರ ಬೀಜ ಮಂತ್ರವೂ ಈ ಮಂತ್ರದಲ್ಲಿ ಬಂದಿದೆ ಹಾಗಾಗಿ ಇದು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶಿವಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಇವತ್ತು ಕೇಳಿದ್ರೆ ಲಕ್ಷ್ಮಿ ತಾಯಿ ಸದಾ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸ್ತಾರೆ ಹಣದ ಕೊರತೆ ದೂರವಾಗುತ್ತದೆ ಕೋಟಿ ಪಟ್ಟು ಅಧಿಕ ಫಲ ಸಿಗ್ತದೆ ಜಾತಕದಲ್ಲಿ ಇರುವ ದೋಷಗಳು ಪರಿಹಾರವಾಗ್ತವೆ ಮೃತ್ಯು ಭಯ ದೂರವಾಗ್ತದೆ ಸಂಸಾರ ಬಂಧನದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮತ್ತು ಮನಸ್ಸು ಶುದ್ಧವಾಗ್ತದೆ ಇವತ್ತು ಈ ಎರಡು ಕೆಲಸಗಳನ್ನು ಮಾಡಿ ಮೊದಲನೇ ಕೆಲಸ ಬೆಳಿಗ್ಗೆ ಶಿವದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಶುದ್ಧ ಎಳ್ಳೆಣ್ಣೆಯಿಂದ ದೀಪ ಹಚ್ಚಿ ಹದಿಮೂರು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ದೇವರಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಬನ್ನಿ ಎರಡನೇ ಕೆಲಸ ಸಂಜೆ ಅಶ್ವತ್ಥ ಮರದ ಕೆಳಗೆ ಕೂಡ ಶುದ್ಧ ಎಳ್ಳೆಣ್ಣೆಯ ದೀಪ ಹಚ್ಚಿ ಐದು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಈ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಥವಾ ಜಪಿಸಿ ಬನ್ನಿ ಹೀಗೆ ಮಾಡುದ್ರಿಂದ ಜೀವನದಲ್ಲಿ ಯಾವತ್ತು ಹಣಕ್ಕೆ ಸಂಬಂಧಿಸಿದ ಸಮಸ್ಯೆ ಬರುವುದಿಲ್ಲ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ವರುದಿನಿ ಏಕಾದಶಿಯಂದು ಯಾವ ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಶ್ರೀ ಭೂವರಾಹ ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವೀಣಾ ಎಚ್ ವೀಣಾ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ತಪ್ಪದೆ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಯಾವ ದಿನ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಅಶ್ವತ್ಥ ವೃಕ್ಷಕ್ಕೆ ಪೂಜೆ ಮಾಡಬಾರದು ಎ ಬುಧವಾರ ಬಿ ಗುರುವಾರ ಸಿ ಶುಕ್ರವಾರ ಡಿ ಶನಿವಾರ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬ ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶಿವ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈಶ್ರೀ ಲಕ್ಷ್ಮೀ ಶಿವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ರೆ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಓಂ ಶ್ರೀಂ ಹ್ರೀಂ ಕ್ಲೀಂ ಶಂ ಶಿವಶಕ್ತಿಯೇ ಮಮ ಸರ್ವ ದುರ್ಗತಿ ಫಟ್ ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये ए मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये ए मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तिये मम सर्वदुर्गतिनाशाय नाशाय फट्